वेंकटनाथार्य कविता केसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदाकृते सन्तः श्रीरङ्गपृथ्वी जगन्नाथाणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः वसन्तवामि சொல்லுங்க प्रशस्ते प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आन्द्रशंस्यम् ययोरासीत् आश्रितेषु अनवग्रहम् सावर्णि చెప్పండి చెప్తారా స్వామి భృషాతుర భృషాతుర సహోదర సహోదర ప్రణయఖండన స్వైరిణ పదేన కిమనేన మే వనమిహ అవనాదిచ్యత ఇతీవ పరిహాయ తన్నివవృతే స్వయం యత్ పురా పదత్రమిదం ఆద్రియే ధృతజగత్రయం రంగిణః గాయత్రి சொல்லுங்க దశవదన వినాశం వాంఛతో యస్య చక్రే దశరథం అనఘోక్తిం దండకారణ్యయాత్రా సచ భరత విమర్తే సత్యసంధః త్వయాసీత్ రఘుపతి పదరక్షే రాజధానీం ప్రయాంత్య దేవకి గారు చెప్పండి అభ్యుపేత స్వామి అన్నా అభ్యుపేత వినివృత్తి సాహస దేవి రంగపతి రత్నపాదుకే అత్యశేత భవతి మహీయస పారతంత్ర్య విభవేన మైథిలీం రాధ சொல்லுங்கம்மா அவ்யாஹதாம் ராதா மாமி அடியன் சொல்றேன் மாமா அவ்யாஹதான் ரகுபதேஹ வஹதஹ பிரதிஜ்ஞாம் ஹம்சாதிரோஹண ரசே விஹதே தரண்யாஹ प्रादान्तिवृत्य
भवति भवतीன்னு இருக்கு भवति नाम சுவதி भवति சுவதி இல்ல भवतिன்னு சொல்லுங்க भवतान् निवृत्य भवति பவதி मणिपादरक्षे மணிபாதரக்ஷே स्पर्शं पदेन ஸ்வர்சம் பதேன विगत விகத व्यवधानकेदम् வியவதானகேதம் कमलारङ्गनाथन् मन्त्राभिषेक मंत्राभिषेक विरहात् विरहात् भजता भजता विशुद्धिं विशुद्धिं संस्कारवर्जन संस्कारवर्जन वशात् वसात् अभिसंस्कृतेन अभिसंस्कृतेन मूर्ध्ना निनाय मूर्ध्ना निनाय भरतो भरतो मणिपादुके त्वां मणिपादुके त्वां रामाज्ञया रामाज्ञया विनिहितामिव विनिहितामिव राज्यलक्ष्मीं राज्यलक्ष्मीं नेक्स्ट कलामालिनी संपत् रक्षार्थमस्य रक्षार्थमस्य जगतो जगतो मणिपादरक्षे मणिपादरक्षे रामस्य रामस्य पादकमलं पादकमलं समये समये त्यजन्त्योः त्यजन्त्योः किं दुष्करं किं दुष्करं तव विभूति तव विभूति परिग्रहो वा परिग्रहो वा किं वा विदेहदुहितुः विदेहतुहितुः कृपणा दशासा कृपणा दशासा सतीश कुमार गाరు सीता सखस्य सीतासखस्य सहसा सहसा चरण सहसा चरणारविन्दात् चरणारविन्दात् भक्त्यानते भक्त्यानते कृतपदा कृतपदा भरतोत्तमाङ्गे भरतोत्तमाङ्गे आरुह्य आरुह्य नागमभितो भवतीवितेने भवतीवितेने मायूरचामरभरम् मायूरचामरभरम् मणिरश्मिजालैः मणिरश्मिजालैः मुरलीकृष्ण गाరు मूर्ध्ना नमस्कारं मूर्ध्ना मुकुंद पदरक्षिणी मुकुंद पदरक्षिणी बिभ्रतस्त्वाम् भ्रतस्त्वाम् आविर्मदस्य आविर्मदस्य रघुवीरमदाबलस्य घुवीरमदावलस्य आमोदिभिः अमोदिभिः सपदि पदि दानजलप्रवाहैः दानजलप्रवाहैः लेभे लेभे चिराद्वसुमती याद्वसुमती रुचिरं विलेपम् रुचिरं विलेपम् गोदागिरिजा आशाः आशाः प्रसादयितुमम्ब प्रसादयितुमम्ब तदा भवत्यां तदा भवत्यां दैवात् दैवात् अकाण्डशरदीव अकाण्डशरदीव समुत्थितायां समुत्थितायां तोकावशेष तोकावशेष सलिलाः सलिलासः
सलिलाः सलिलाः सहसा बभूवुः सहसा बभूवुः साकेत साकेत यौवत यवत विलोचनवारिवाहाः विलोचनवारिवाहाः विजय अन्ते वसन् अन्ते वसन्ने अचरमसः अचरमसः कवेः कवेः स योगी स योगी वन्यान् प्रगृह्य वन्यान् प्रगृह्य विविधान् विविधान् उपदाविशेषान् उपदाविशेषान् आतस्तुषीम् आतस्तुषीम् रघुकुलोचितम् रघुकुलोचितम् औपवाह्यम् औपवाक्यम् प्रत्युज्जगाम प्रत्युज्जगाम भवतीम् भवतीम् प्रतोपनीताम् भरतोपनीताम् भूमा मुकुन्द मातः मातः त्वदागमन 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 இல்ல கா அப்படி இல்ல त्वदागमन त्वदागमन मङ्गलदर्शिनीनाम् मङ्गलदर्शिनीनाम् साकेतपक्ष्मलदृशाम् साकेतपक्ष्मलदृशाम् चटुलाक्षिभृङ्गैः चटुलाक्षिभृङ्गैः जातानि जातानि तत्र सहसा तत्र सहसा मणिपादरक्षे मणिपादरक्षे वातायनानि वातायनानि वदनैः वदनैः शतपत्रितानि शतपत्रितानि नेक्स्ट न्यू कमर्स कण्णन् सोलु कण्णन् प्रेम साकेतसीम्नि कण्णन् இல்லையா साकेतसंज्ञे भवति भवति मणिपादरक्षे मणिपादरक्षे माङ्गल्य माङ्गल्य लाजनिकरैः लाजनिकरैः अवकीर्यमाणा अवतीर्यमाना कीर्तिस्वयम् कीर्तिस्वयम् वरपतेः वरपतेः वरपदे भरतस्य काले रदीष्यकाले वैवाहिकी जननी जननी वर्णिशिखेव अग्निशिखेव रेजे येजे नरसिंहन् स्वामी छत्रेन्दुमण्डलवती छत्रेन्दुमण्डलवती मणिपादुके त्वं मणिपादके त्वं व्याधूतचामर यादूससामर कलाप कलाप शरप्रसूना शरप्रसूना सद्यो सत्यो बभूविथ बभूवित समग्रविकासहेतुः समग्रविकासहेतुः साकेत साकेत पौरवनिता पौरनित पौरवनिता पौरवनिता नयनोत्पलानां ఏనోత్పలానాం చెప్పండి మా భగవన్ ప్రైక్షంత
वक्त्रैः वक्त्रैः मणिपादरक्षे मणिपादरक्षे शत्रुञ्जयम् शत्रुञ्जयम् शैलमिवाधिरूढाम् शैलमिवाधिरूढाम् रामाभिधान रामाभिधान प्रतिपन्नहर्षैः प्रतिपन्नहर्षैः उत्तारितैः उत्तानितैः उत्तरकोसलास्त्वाम् उत्तरकोसलास्त्वां కంటిన్యూ చేయండి. ద్రష్టుం తదా द्रष्टुं तथा రాఘవపాదరక్షే राघवपादरक्षे సీతామివ త్వాం सीतामिव त्वां వినివర్తమానాం विनिवर्तमानाम् ఆసన్ आसन् అయోధ్యాపురసుందరీణాం अयोध्यापुरसुन्दरीणाम् ఔత్సుక్యలోలాని औत्सुक्यलोलानि విలోచనాని. विलोचनानि గాయత్రి சொல்லுங்க. ఆస్థాయ తత్ర आस्ताय तत्र స్ఫుటబిందునాదం स्फुटबिन्दुनादं స్తంభే రమం स्तम्भेरमं తాదృశ సన్నివేశం तादृशसन्निवेशम् అదర్శయస్త్వం अदर्शयस्त्वं పురమధ్యభాగే पुरमध्यभागे పాదావని पादावनी త్వత్ప్రణవ त्वत्प्रणव ఆశ్రయత్వం. आश्रयत्वं గోదాగిరిజ చెప్పండి. దశగ్రీవ दशग्रीवा స్తంభే రమ स्तम्भे रमा దళన दळन దుర్దాంతహృదయే दुर्दान्तहृदये విహార స్వాచ్ఛంద్యాత్ विहारस्त्वं छान्द्यात् విశతి विशति రఘుసింహే रघुसिंहे వనభువం वनभुवं స్వవాత్సల్య स्ववात्सल्या క్రోడీకృత क्रोडीकृत భరతశాభైవ భవతి भरतशाभैव भवति భరతశాభైవ భవతి भरतशाभैव भवति నిరాబాధాం निराबाधां పాదావని पादावनि న విజహౌ न विजहौ కోసలగుహాం. कोसलगुहां మురళీకృష్ణ గారు. కైకేయి కైకేయి వరదాన ప్రదాన దుర్దిన దుర్దిన నిరాలోకస్య నిరాలోకస్య లోకస్య యత్ లోకస్య యత్ ప్రాణార్థం ప్రాణార్థం రతేన భరతేన భవ్యమనసా భవ్యమనసా సాకేతమానీయత సాకేతమానీయత రామత్యాగసహైః రామత్యాగసహైః అసహ్య విరహం సహ్యవిరహం రంగక్షితీంద్రస్య తత్ రంగక్షితీంద్రస్య తత్ పాదత్రాణం ఆదత్రాణం అనన్యతంత్ర అనన్యతంత్ర పడితేః ఫణితేః ఆపీడమీడీమహి. ఆపీడమీడీమహి. వసంతమామి పడింది. సముపస్థితే వసంతమామి சொல்லுங்க. సముపస్థితే సౌపస్థితే ప్రదోషే సౌపస్థితే ప్రదోష సహసా ప్రదోష సహసా వినివృత్య వినివృత్య చిత్రకూటవనాత్ చిత్తకూటవనాంతే
अभजत आपजत पुनर्जनपदम् पुनर्जनपदम् वत्सम् वत्सम् धेनुरिव धेनुरिव पादुके इव भवति पादुके भवति। इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीवेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रतिप्रस्थानपद्धतिः सम्पूर्णा ஒரு தடவை எல்லாரும் இது பண்ணுங்க, ஒரு சொல்லிடலாம். प्रतिप्रस्थान पद्धति प्रशस्ते रामपादाभ्यां पादुके परिपास्महे आन्द्रशंस्यं ययोरासीत् आश्रितेष्वनवग्रहं वृषातुर सहोदर प्रणयखण्डन स्वैरिणा पदेन किमनेन मे वनविहावनादिच्छता इतीव परिहाय तन्निबभृते स्वयं यत्पुरा पदत्रमिदमाद्रिये धृतजगत्त्रयं रङ्गिणः दशवदन विनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा स च भरतविमर्दे सत्यसन्धस्त्वयासीत् रघुपति पदरक्षे राजधानीं प्रयान्त्या अभ्युपेत विनिवृत्तिसाहसा देवी रङ्गपति रत्नपादुके अत्यशेत भवती बहीयसा पारतन्त्रविभवे न मैथिलीम् अव्याहतां रघुपतेः भगत प्रतिज्ञा मंसाधिरोहणरसे विहते धरण्याः प्रादान्निवृत्य भवती मणिपादरक्षे स्पर्शं पदेन विगतव्यवधानखेदं मन्त्राभिषेकविरहात् भजता विशुद्धिं संस्कारवर्जनवशात् अपि संस्कृतेन मूर्ध्ना निनाय भरतो मणिपादुके त्वां रामाज्ञया विनिहिता विभराज्यलक्ष्मीं रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकमलं समकेत जन्त्योः किं दुष्करं तव विभूति परिग्रहो वा किं वा विदेह दुहितुः कृपणादशासा सीता सकस्य सहसा चरणारविन्दात् भक्त्यानते कृतपदा भरतोत्तमाङ्गे आरुह्य नागमपितो भवती वितेने मायूरचामरभरं मणिरश्मिजालैः मूर्ध्ना मुकुन्द पदरक्षिणि बिभ्रतस्त्वामाविर्मदस्य रघुवीरमदाबलस्य आमोदिभिस्तपदिदान जलप्रवाहैः लेभे चिराद्वसुमतीर्चिरं विलेपम् आशाप्रसादहितमम्ब तदा भवत्यां दैवादकाण्डशरदीपसमुत्थितायां स्तोकावशेषसलिलाः सहसा बभूवुः साकेतयौवतविलोचनवारिवाहः अन्ते वसन्नचरमसः कवेः स योगी वन्यान् प्रगृह्य विविधान् उपदाभिशेषान् आतस्तुषीं रघुकुलोचितमुपवाक्यं प्रत्युज्जगाम भवतीं भरतोपनीताम् मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मणदृशां चटुलाक्षिभृङ्गैः जातानि तत्र सहसा मणिपादरक्षे माता जनानि वदनैः शतपत्रितानि साकेतसीम्नि भवति मणिपादरक्षे माङ्गल्यलाजनिकरैरवकीर्यमाणा कीर्ति स्वयं वनपतेर्भरतस्य काले वैवाहिकी जननि वह्निशिखे वरेजे छत्रेन्दुमण्डलवती मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूनां सद्यो बभूवित समग्रविकासहेतु साकेतपौरवनितानकिनोत्पलानां प्रैक्षन्तवक्त्रैर्मणिपादरक्षे शत्रुञ्जयं शैलविवाधिरूढां रामाभिधानप्रतिपन्नहर्षैः उत्तारितैः उत्तरकोसलास्त्वाम् द्रष्टुं तदा राघवपादरक्षे सीताविवत्त्वां विनिवर्तमानाम् आसन् अयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि आस्ताय तत्र स्फुटबिन्दुनादं स्तम्भेरवं तादृशसन्निवेशम् आदर्शयस्त्वं पुरमध्यभागे पादावनि त्वत्प्रणवाश्रयत्वं दशग्रीवसम्भेरिमादडनदुर्गां तहृदये विराविहारस्वाच्छन्द्यात्
విశతి రఘుసింహే వనభువం సంవాత్సల్య క్రోడీకృత భరత శాభైవ భవతి నిరాబాధాం పాదావరణ విజహౌ కోసలుగః కైకేయీ వరదానదుద్దిరనిరా లోకస్య లోకస్య గతే త్రాణార్థం భరతేన భవ్యమనసా సాకేతమానీయత రామత్యాగసహైరసఖ్యవిరహం రంగక్షతీంద్రస్య తత్ పాదత్రాణమనన్యతంత్ర పఠితేరాపీడమీడీమహే సముపస్థితే ప్రదోషే సహసా వినివిత్త చిత్రకూట వినావనాత్ అభజత పునర్జనపదం వత్సం ధేనుపాదుకే భవతి కవితార్కసింహస్య సర్వతంత్ర స్వతంత్రస్య శ్రీమద్వేంకటనాథస్య శ్రీ వేదాంతాచార్యస్య రంగనాథ పాదుగా సహస్రే ప్రతిప్రస్థాన పద్ధతి సంపూర్ణా కవితార్కసింహాయ కళ్యాణ గుణశాలినే శ్రీమతే వెంకటేశాయ వేదాంత గురవే నమః. మళ్ళీ ఇంకో క్లాస్ చూస్తాం, అப்புறம் பார்க்கலாம்.